वारिणः स्नापयामि रामानुजं वारिणः स्नापयामि सौमित्रं वारिणः स्नापयामि लक्ष्मीवर्धनं वारिणः स्नापयामि रामानुजं वारिणः स्नापयामि कपिराजं वारिणः स्नापयामि हनुमन्तं वारिणः स्नापयामि शब्दराशिं वारिणः यदञ्जेनातिरोहति एतावानस्य महिमा अतो ज्ञायागुच्चपूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतोर्धवुदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतु शासनानशने अभि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अप्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिधयः सप्तः समिधः कृताः देवा यद्यज्ञं तन्वानाः आबध्नन् पुरुषं वशं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त ऋषयक्षये तस्माद् यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याक्षये तस्माद् यज्ञात् सर्वहुतः अर्चस्सामानि जज्ञिरे छन्दागुंसि जग्निरे तस्मात् यजस्तस्मादजायत तस्मादश्वा जायन्त ये व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरो बाधावुच्येते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः अध्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीष्णोज्जो समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकाघन्नकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तवारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते माता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् मृदिशस्सदस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्तायनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवा अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विददद्रूपमेति तत्पुरुषस्व विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः ध्यायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य
प्रजापति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देव अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्त इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा दक्षं यावृणीमहे गातुं यज्ञाय घातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानवृषेभ्यः ऊर्ध्वं जिगातु भेषजं न अस्ति द्विपदे चतुष्पदे ॐ शान्तिः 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 सह न भवतु सह नौ भुनक्तु सह वीर्यङ्करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 विष्णोर्नकं वीर्यानि प्रवोचं यः पार्थिवानि विममे रजाघं तया अस्कमायदुत्तरगं ददस्तं विचक्रमानस्त्रेद मृगाय विष्णो रराटमस विष्णो पृष्ठमस विष्णो चत्रेस्त विष्णो स्यूरस विष्णो ध्रुवमस वैष्णवमस विष्णवे त्वा तदस्य प्रियमभिपाथो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य सहिवं दुरित्था विष्णोः पदे परमे मध्ववुत्सः प्रतद्विष्णस्तवते वीर्याय मृगानभीमक्कचरो गिरिष्टा यस्योरुषु त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा मात्रया तनुवामृतानते महित्वमन्मस्तवन्ति उभेते विद्मर्जसि पृथिव्या विष्णो देवत्वं परमस्य वित्से चक्रमे पृथिवी मेषयेतां क्षेत्राय विष्णुर्मनिषेदसस्यन् ध्रुवासो अस्य कीरयोजना सवुरुक्षितिगुं सुजनिमाचकार देव पृथिवी मेषयेतां क्षेत्राय विष्णुर्मनिषेदसस्यन् प्रविष्णुरस्तु तमसस्तवीयान् त्वेषगुह्यस्य स्थविरस्य नाम ॐ वरं विष्णुर्वरेणीयं भर्गो माया च धीमहि तन्नो विष्णुः प्रचोदयात् देवा अवन्दनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधान तदेवदा समूढमस्य पागुं सुरे त्रीनिवधा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि वत्सदयत व्रतानि वत्ससे इन्द्रस्य युज्यः सखा विष्णो परमं पदकं ददा पश्यन्ति सूरयः दिवेव चक्षुरा ततं तद्विप्रास विमन्यव जाग्रवान् सत्समन्दते विष्णोर्यत्परमं पदम् सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणकं हरम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मा
ఆత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మన్నారాయణ పరః నారాయణ పరం బ్రహ్మతత్వం నారాయణ పరః నారాయణ పరో ధ్యానం నారాయణ పరః యజ్జకించిజ్జగత్ సర్వం దృశ్యతే శ్రూయతేపి వా అంతర్బహిర్తదః సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కమిగుం సముద్రేం తం విశ్వశంభువం పద్మకోశ ప్రతీకాశకం హృదయం చాప్యదోమకం అధో నిశ్చావితస్యాం తేనాభ్యాముపరి తిష్టతే మాలమాలాకులం భాతి విశ్వస్యాయతనం మహత్ సందదగుం శిరాభిస్థులం భత్యాకోశన్నిభం తస్యాం తే సుశిరగుం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం మధ్యే మహానగ్నిర్విశ్వార్చిర్విశ్వతోమకః శోగ్రభుగ్విభజం తిష్టన్నాహారమజరః కవిః జలోద్భవదస్యాయైరస్మయస్య సంతతా సందాపయతి స్త్వం దేహమాపాదతలమస్తకః మధ్యే వైనిశికా అనియోద్వా వ్యవస్థితః నీలతో యదమధ్యస్తాద్విద్యుల్లేకే వభాస్వరా శ్రీమారశోకవత్వన్బీబీతావాస్వచ్చనోపమా తస్యాశిఖాయా మధ్యే పరమాత్మ వ్యవస్థితః మసశివసాహరస్యేంద్రస్వోష్పర్వర్మస్వరాట్ అర్ధకం సత్యం పరబ్రహ్మ పురుషం కృష్ణపింగళం ఉద్ధరేతం విరూపాక్షం విశ్వరూపావై నమో నమః నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాతు ఓం హిరణ్యవర్ణాం హరిణీం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం ఆవహ జాతవేదో లక్ష్మీమనపగామినీం తస్యాం హిరణ్యం వింధేయం గామస్వం పురుషాణం అశ్వపూర్వాం రథమద్యాం హస్తినాద ప్రబోధిని శ్రియం దేవీమువప్పయే శీర్ణా దేవీ జుషదా కాంసోస్మితాం హిరణ్యప్రాకారామార్ద్రాం జ్వలంతీం తృప్తాం తర్పయంతి పద్మే స్థితాం పద్మవన్నాం తామియోపప్పయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతి శ్రియం లోకే దేవి జుష్టాముదారా త్వాం పద్మనీమీం శరణమహం ప్రపద్యే లక్ష్మీమేనశ్చ తాం వృణే దిత్యవర్ణే తపసోధిజాతో వనస్పతిస్తవ వృక్షోధబిల్వః తస్య ఫలాని పదానుదంతు మాయాంతమాయాచ్చ బాహ్యా లక్ష్మీః ఉపైతు మాం దేవసకః కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోऽస్మి రాష్ట్రేऽస్మిన్ కీర్తిమృద్ధిం దదాతు మే విభాసామలాన్ జ్యేష్ఠామలక్ష్మీం నాశయామ్యః అభూతిమసమృద్ధిం చ సర్వాన్నిర్నుద మే గృహాత్ దద్ధారాం ధురాదృశాం నిత్యపుష్టాంగరీషణీం ఈశ్వరీగుం సర్వభూతానాం తామిహోపహ్వయే శ్రియం మనసః కామమాకూతిం వాచः సత్యమసీమహి పశూనాగం రూపమన్నः సమయశ్రీశ్రియతాం యసః కర్దమేన ప్రజా భూత మయి సంభవ కర్దమా వాసయ మే కులే మాతరం పద్మమాలిని ఆపస్రజంతు స్నిగ్ధాని చిక్త
क्लीतवसमे गृहे निजदेवीं मातरं त्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्वो स्वा विन्ध्येयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्ना ध्यायादधे आयङ्गौः पृस्निरक्रमे दशनन्मातरं पुनः पितरं च प्रयन्सुवः त्रिगुंसद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानप्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः यत्वा क्रुद्धः परोवपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्तोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे दित्या विश्वे तद्देव वसवश्च समाभरन् मनो ज्योतिर्जुषतामाद्यं विच्छिन्नं यज्ञगुं समिमं ददातु बृहस्पतिस्तनुतामिमं नो विश्वे देवा इह मादयन्ताम् सप्तते अग्ने समिधः सप्त जिह्वामप्रियाणि सप्तहोत्रा పళ్ళరసాలు तदात्वा यजन्ति सप्तयो नीरापृणस्वाघृतेन पुनरूर्जा निवर्तस्व पुनरग्न ईशायुषा पुनर्नः पाहि विश्वतः सहरय्या निवर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्निया विश्वतस्परीं मेदिनी देवी वसुन्धरी स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं विष्णुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी रसने सत्यायने सीदा समुद्रवते सावित्री हनो देवी मह्यकी महाधरणि महोद्यतिस्था शृंगे शृंगे यज्ञे यज्ञे विभीषणी इंद्रपत्नी व्याजनी सुरसित इह वायुपरि जलशयनी स्वयं धारा सप्त्यं थो परिमेदिनी सोपरिधत्तंगाया धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। వాద్యం చేయండి.
ಕೃಷ್ಣ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ ಬೇಗನೆ ಬಾರೋ ಮುಖವನ್ನೇ ತೋರೋ ಬೇಗನೆ ಬಾರೋ ಮುಖವನ್ನೇ ತೋರೋ ಬೇಗನೆ ಬಾರೋ ಮುಖವನ್ನೇ ತೋರೋ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ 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 ಕಾಲಲಂದುಗೆ ಗೆಜ್ಜೆ ನೀಲದ ಬಾಬುಲಿ ಕಾಲಲಂದುಗೆ ಗೆಜ್ಜೆ ನೀಲದ ಬಾಬುಲಿ ನೀಲವರ್ಣನೆ ನಾಟ್ಯವಾಡುತ್ತ ಬಾರೋ ನೀಲವರ್ಣನೆ ನಾಟ್ಯವಾಡುತ್ತ ಬಾರೋ ಕೃಷ್ಣ ನೀ ಬೇಗನೆ ಬಾರೋ ತಾಯಿಗೆ ಬಾಯಲ್ಲಿ ಜಗವನ್ನು ತೋರಿದ ತಾಯಿಗೆ ಬಾಯಲ್ಲಿ ಜಗವನ್ನು ತೋರಿದ ಕೃಷ್ಣ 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 ತಾಯಿಗೆ ರಾತ್ರಿಃ ಪ್ರತಿಧೀಯತಾಮ ಶಮುಷಾನೋ ವ್ಯುಚ್ಯತು ಶಮಾದಿತ್ಯ ಉದೇತು ನಃ ಶಿವಾ ನಶ್ಯಂತಮಾ ಭವ ಸುಮೃಡೀಕಾ ಸರಸ್ವತಿ ಮಾತೆ ವ್ಯೋಮ ಸಂದೃಶಿ ಇಡಾಯೈವಾಸ್ತ್ವಸಿ ವಾಸ್ತು ಮದ್ವಾಸ್ತು ಮಂತೋ ಭೂಯಾಸ್ಮ ಮಾ ವಾಸ್ತೋಶ್ಚಿತ್ಸ್ಮಹ್ಯವಾಸ್ತು ಸ ಭೂಯಾ ದ್ಯೋಸ್ಮಾನ್ ದ್ವೇಷ್ಟಿಯಂಚ ವಯಂ ವಿಷ್ಮಃ
तिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठया स्थित्स्मह्यप्रतिष्ठः स भूया योऽस्मान् द्वेष्टियं च वयं द्विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूतयसे द्वाभिमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिरुहितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भूर्मयो भूर्नो हृदे प्रणायो गुंशिदारिषतु इन्द्रस्य गृहोऽसितं त्वा प्रपद्ये सघुस्सा स्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुजयावृता कस्ता सच्यो मधानं मघुं विष्टो मत्सदन्तसः धृडाचिदारुजेवसु अभीषु नः सखीनामविता चरितॄणाम् शतं भवास्यूतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमूर्नु हि पूर्धिचक्षुर्मुमुग्ध्यस्मान् निदयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिश्रवन्तु नः ईशानावार्याणां क्षयन्तेश्चरुषणीनाम् अपोयाजामि भेषजम् सुमित्रानापवोषधयस्तन्तु दुर्मित्रास्तस्मै भूय सूर्योऽस्मान् द्वेष्टियं च वयं द्विष्मः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजयते हनः शतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया यजन्भदा आपो जनयदाचनः पृथिवी शान्ता शाग्निना शान्ता सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्ति ओषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्व शान्ति पुरुष शान्तिर्ब्रह्म शान्ति ब्राह्मण शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः तया गुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि
मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामङ्गुश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाः शिशुः उदायुषा स्वायुषो दोषदीनागं रसेनोत्पद्यन्यस्य सुष्मेनोधस्तामृतागम् अनु तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरतो पश्येम शरदस्सतं जीवेम शरदस्सतं नन्दाम शरदस्सतं मोदाम शरदस्सतं भवाम शरदस्सतगुं शृणवाम शरदस्सत बभ्रवाम शरदस्सतमजीतास्याम शरदस्सतम् यबुदगान् महतोर्नवाद्विभ्राजमान शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यस्य ब्रह्मण आनीस्तो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महिधारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगुं सदेव यदहं वेद तदहं धारयामि मामद्वेदोऽधिविस्रजतु मेधामनीषे माभिषदागुं समीची भूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि आभिर्गेर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्रारुजासि भूयिष्ठभाजो अधते स्यामः ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः सन्त्वासिञ्चामि यजुषा प्रजामायुद्धनं च ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ तत्संयोरावृणीमहे गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः వాద్యం చేయండి మగ పమగ రి సా రి మగ రి స రి మమగ దని గ గ ప స స ని ద ప మగ రి స రి మగ
ri sa ri ma ma da da ni ga ga pa sa da ni da pa ma ga pa ma ga ri sa ri ma ga ri sa ri ma ma da da ni ga ga pa sa da ni da pa ma ga pa ma ga ri sa ri ma ma da da ni ga pa pa sa sa ri ma ma ga ga ri ri sa sa ni ni da da pa pa ma ga ri sa ri ma ma da da ni ga pa pa sa sa ri ma ma ga ga ri ri sa sa ni ni da da pa pa ma ga ri रघुवंश सुदाम्बुधि चन्द्र श्री राम राम राजेश्वरा रघुवंश सुदाम्बुधि चन्द्र श्री அலைப்பாயுதே கண்ணா என் மனம் அலைப்பாயுதே அலைப்பாயுதே கண்ணா என் மனம் அலைப்பாயுதே ஆனந்த மோகன வேணுகானமதில் அலைப்பாயுதே கண்ணா என் மனம் அலைப்பாயுதே ஆனந்த மோகன வேணுகானமதில் அலைப்பாயுதே கண்ணா என் மனம் அலைப்பாயுதே உன்னானந்த மோகன வேணுகானமதில் அலைப்பாயுதே கண்ணா என் மனமிக அலைப்பாயுதே உன்னானந்த மோகன வேணுகானமதில் அலைப்பாயுதே கண்ணா என் மனமிக அலைப்பாயுதே உன்னானந்த மோகன வேணுகானமதில் அலைப்பாயுதே கண்ணா विष्णुर्वां रक्षतचक्रमूर्ध्वं धनुः पूर्वकं शक्तिरदक्षिणमपरं गतोदे चेनन्दकोधस्ता वासुकिरन्तरे श्वितरे स्त्राः विघ्नो विघ्नाधीशो प्रसादादिन्द्रो भयादुःखाद्यमो वरुणो विक्रमात् कुबेरोर्दक्षयात् श्रीसर्वाभ्य ऊनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु गोविन्द ओम बृहस्पतिर्देवानामिमं यज्ञं बृहतो मे दधातु बृहस्पतिवेतये नमः बृहस्पतिः सोमं दधातु बृहस्पतिर्यज्ञं दधातु बृहस्पतिवेतये नमः गोविन्द ओम बृहस्पते अतियदर्योरहाद्युमद्भिभाति क्रतुमज्जनेषु यद्दीत यच्छवतर्त प्रजा तदस्मासु द्रविणं देहि चित्रम् उपयाम गृहीतोऽसि बृहस्पते त्वेषते योनिः बृहस्पतिवेतये नमः गोविन्द ओम विष्णुर्मां रक्षतु चक्रमूर्ध्वं धनुः पूर्वकं शक्तिरदक्षिणमपरं गतोदे चेनन्दकोधस्तात् वासुकिरन्तरे श्वितरे स्त्राः गोविन्द
మంగళం కోశలేంద్రాయ మహనీయ గుణాభ్యయే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం వేద వేదాంత వేద్యాయ మేఘస్యామలమూర్తయే పుంసాం మోహన రూపాయ పుణ్యశ్లోకాయ మంగళం హనుమత్ సీతా లక్ష్మణ సమేత రామచంద్ర స్వామికి గోవింద. ఓం ఆపోహిష్టామయో భవస్థాన ఊర్జే దధాతన మహేరణాయ చక్షసే యో వస్యపదమోరసస్తస్య భాజయతే హనః ఉసతీరివ మాతరః తస్మారంగమామభోజస్య క్షయాయ జన్మథాం ఆపో జనయథా చనః. ఓం హిరణ్యవర్ణాతు చ యః పావకాయాతు జాతః కశ్యపోయాశ్వింద్రః అగ్నియాగర్భం దధిరే విరూపాస్తానాపస్య గుస్యోనా భవంతు యా సాగుం రాజా వరుణో యాతి మధ్యే సత్యాన్ రతే అవపశ్యంజనానాం మధుశ్చుతస్తు చ యో యాః పావకాస్తానాపస్య గుస్యోనా భవంతు యాసాం దేవాదివి కృణ్వంతి భక్షమ్యాంతరిక్షే బహుధా భవంతి యాః పృథివీ పయసోందంతి శుక్రాస్తానాపస్య గుస్యోనా భవంతు శివేన మా చక్షుషా పశ్యతాపస్య వయా తనువోపస్పృశతత్వచం మే సర్వాగుం అగ్నేగుం రప్షుషదో హువేవో మయి వర్చో బలమోచో నిదత్తా యదదః సంప్రయతిరహావనదతాహతే తస్మాదానబ్ద్యో నామస్థతా వో నామాని సింధవః యత్ప్రేషితా వరుణేన తాస్సి భగం సమవల్గతః తదా ఆప్నోదింద్రో వో యతేస్తస్మాదాపో అనుస్థనా అపకామగ్గుస్యందమానా వీవరతవోహికము ఇంద్రో భస్యక్తిభిర్దేవైస్తస్మాద్వార్నామవోహితం ఏకో దేవో అప్యతిష్టత్స్యందమానా యథావశం ఉదానిషుర్మహేరితి తస్మాదుదకముచ్యతే ఆపో భద్రాఘృతమిదాప ఆసురగ్ని సోమో బిభ్రత్యాపయుత్తా సహ వర్చసాగన్ ఆదిత్మస్యామ్యుతమా శృణోమ్యామాఘోషో గచ్చతి వాంగ్నాసాం మన్యే భేజానో అమృతస్య దర్హి హిరణ్యవర్ణ ఆతృపం యదావహ ఆపోష్టామయో భువస్థాన ఊర్జే దధాతన మహేరణాయ చక్షసే నామదం తస్సదమాద్యేషు వయగ్గుస్యామపతయోరయీణాం వైశ్వానరోరశ్మిభిర్మా పునాతు వాతః ప్రాణేనే శిరోమయో భూః ద్యావా పృథివీ పయసాపయోభిః అతావరే యజ్ఞియే మా పునీతాం బృహద్భిः సవితస్త్రుభిः వరిశిష్ఠైర్దేవమన్మభిः అగ్నేర్దక్షైః పునాహిమా येन देवा पुनता येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरभ्येति
अर्षिभिः सम्भृतगुं रसं सर्वगुं सपूतमश्नाति स्वधितं मातरिश्वना पावमानीर्योरध्येति अर्षिभिः सम्भृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः अर्षिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानेर्दिशन्तु नः इमं लोकमधो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः अर्षिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीते सहमा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमुरणाभिः पुनातु मां जातवेदामोर्जयन्त्या ॐ वारे सदस्रः कवीनां पत्युः प्रत्यावनिताक्षतंश्च भूयो भूत्यै भुवनस्य पुष्ट्यै स्नायेतयः सङ्गतं स्नापयामि रामं वारिणा स्नापयामि सीतां वारिणा स्नापयामि रामानुजं वारिणा स्नापयामि कपिराजं वारिणा स्नापयामि ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ अध पुरुषो नारायणो कामयता अध पुरुषो ह वै नारायणः कामयतः प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद् द्वादशादित्या रुद्रावशवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणा प्रवर्तन्ते नारायणे प्रलीयन्ते हनुमत् सीता लक्ष्मण समेत रामचंद्र स्वामी की गोविंदा गोविंदा गोविंदा। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि
సత్యం వదిష్యామి తన్మామవతు తద్వక్తారమవతు అవతు మాం అవతు వక్తారం ఓం శాంతి శాంతి శాంతి